शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरो मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो अनन्तगुणसम्पन्ना अनन्ताभिधयाश्रिता अनन्तज्ञानधात्रीं तां मातरं प्रणुमो वयं गैर्वाण्या संविबोधेन जीवनं मौल्यसंयुतं या करोत्तां नमाम्यम्बां शारदामूर्तरूपिणीं मातामहमहाशैलं महस्तदपितामहं कारणं जगतां वन्दे कण्ठादुपरिवारणम् मालासुधा कुम्भविबोधमुद्रा विद्या विराजत्करवारिजाताम् अपारकारुण्यसुधाम्बुराश्रिं श्रीशारदाम्बां प्रणतोऽस्मि नित्यम् श्रीशारदाम्बां प्रणतोऽस्मि नित्यम् श्रीशारदाम्बां प्रणतोऽस्मि नित्यम्। राम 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 कार्तिक। राम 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 विहाश्री। अद्य कः विशेषः इति जानासि किम्? अद्य कः विशेषः? अद्य शरन्नवरात्रिपर्वणः द्वितीयः दिवसः अस्ति। अतः गीतगोविन्दसंस्कृतसङ्घस्य सहकारनगर शाखायाः छात्राः वयं श्री शारदा परमेश्वर्याः सेवां कर्तुं राममन्दिरम् आगताः स्मः। आं वा, अत्र किं कुर्मः? इह श्लोकान् वदामः, गीतान् गायामः, नाटकं नटामः, नामसङ्कीर्तनं च कुर्मः। आं किमु? अहमपि आगच्छामि, अहमपि उत्सुकः। अस्तु अस्तु, अवश्यम्। आगच्छन्तु सर्वे, गच्छामः। संस्कृतरसानन्दम् अनुभवामः, श्री शारदायाः अनुग्रहं च प्राप्नुमः। अद्यतनकार्यक्रमस्य शुभारम्भः गणाधिपपञ्चरत्नस्तोत्रेण कुर्मः। रागलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानसाघसङ्घवारणोद्यतम् सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रतं
श्रमापनोदनक्षमं समाहितान्तरात्मनां स्वमादिभिः सदार्चितं क्षमानिधिं गणाधिपम् रमाधवादिपूजितं यमान्तकात्मसम्भवं क्षमादिषड्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवाच्चिरायुषोऽधिकश्रियः सुसूनवो न संशयः चिरायुषोऽधिकश्रियः सुसूनवो न संशयः चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। इदानीम् अत्र आगतेभ्यः सर्वेभ्यः स्वागतं व्याहरति भ्राता नमनः। माला सुधा कुंभ विबोध मुद्रा विद्या विराजत करवारी जाताम् अपार कारुण्य सुधां पुराशिं श्री शारदाम्बां प्रणतोऽस्मि नित्यम्। राम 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 नमस्सभायै सभापतिभ्यश्च। आद्य शरन्नवरात्रि महोत्सवस्य अवसरे गीतगोविन्द संस्कृत संघस्य सहकारनगर शाखायाः छात्राः वयम् अभिनव विद्यातीर्थ महास्वामिभिः प्रतिष्ठितायाः श्री शारदा परमेश्वर्याः सेवा कर्तुम् उत्सुकाः स्मः। अत्र कार्यक्रमं द्रष्टुम् आगतेभ्यः सर्वेभ्यः बद्धेन अञ्जलिना नतेन शिरसा स्वागतं व्याहरामः। स्वागतं सुस्वागतम्। धन्यवादः। भगवद्गीता किञ्चिदधीता गङ्गाजललव कणिकापीठ इति आचार्यैः उक्तम्। अधुना वयं श्रीमद्भगवद्गीतायाः मोक्षसन्न्यासयोगस्य कतिपयश्लोकान् वदामः। प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून गतासूंश्च नानुशोचन्ति पण्डिताः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्
त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः रोचते गुणसङ्ख्याने यथावत् शृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथग्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत् कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवानीतिर्मतिर्मम। कृष्णाय वासुदेवाय देवकीनन्दनाय च
नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। इदानीं तोटकाचार्येण रचितं स्तोत्रं तोटकाष्टकम्। विदिताखिल शास्त्रसुधा जलधे महितोपनिषत् कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्कर देशिक मे शरणं। करुणावरुणालय पालय मां भवसागर दुःखविदूनहृदम्। रचिताखिल दर्शन तत्त्वविदं भवशङ्कर देशिक मे शरणं। भवता जनता सुविता भविता निजबोध विचारण चारुमते कलयेश्वर जीव विवेकविदं भवशङ्कर देशिक मे शरणं। भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता। मम वारय मोहमहाजलधिं भवशङ्कर देशिक मे शरणं। सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता। अतिदीनमिमं परिपालय मां भवशङ्कर देशिक मे शरणं। जगतीमवितुं कलिताकृतयो विचरन्ति महामहसश्चलतः। अहिमांशुरिवात्र विभासि गुरो भवशङ्कर देशिक मे शरणं। गुरुपुङ्गव पुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः। शरणागतवत्सल तत्त्वविधे भवशङ्कर देशिक मे शरणं। विदितान मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो। धृतमेव विधेहि कृपां सहजा भवशङ्कर देशिक मे शरणं। भवशङ्कर देशिक मे शरणं। भवशङ्कर देशिक मे शरणम्। शृङ्गक्ष्माभृन्निवासा श्री शारदाम्ब सकलकलास्वरूपिणी अपारकारुण्य सुधाम्भुराशिः। तां मातरम् इदानीं भक्त्या स्तुत्यामः। शृङ्गक्ष्माभृन्निवासे शुकमुखमुनिभिः सेव्यमानाङ्घ्रिपद्मे स्वाङ्गच्छाया विधूतामृतकरसुरराट् वाहने वाक्सवित्री। शम्भुः श्रीनाथ मुख्यामरवरनिकरैः मोदतः पूज्यमाने विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यं। कल्यादौ पार्वतीशः प्रवरसुरगणप्रार्थितश्रौतवर्त्म-प्राबल्यं नेतु कामो यतिवरवपुषा गत्ययां शृङ्गशैले संस्थाप्यार्चां प्रचक्रे बहुविधनुतिभिः सा त्वमिन्द्वर्धचूडा। विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यं। पापौघं ध्वंसयित्वा बहुजनिरचितं किं च पुण्यालिमारात् सम्पाद्यास्तिक्य बुद्धिं। श्रुतिगुरुवचनेष्वादरं भक्तिदार्ढ्यं देवाचार्यद्विजातिष्वपि मनुनिवहे तावकीने नितान्तं। विद्यां शुद्धां च बुद्धिं
कमलजदयिते सत्वरं देहि मह्यम् विद्यामुद्राक्षमालामृतघटविलसत्पाणिपाथो जजाले विद्यादानप्रवीणे जडबधिरमुखेभ्योऽपि शीघ्रं न तेभ्यः कामादीनान्तरान्मत्सहजरिपुवरान् देवि निर्मूल्य वेगात् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् कर्मस्वात्मोचितेषु स्थिरतरधिषणां देहदार्ढ्यं तदर्थं दीर्घं चायुर्यशश्च त्रिभुवनविदितं पापमार्गाद्विरक्तिं सत्सङ्गं सत्कथायाः श्रवणमपि सदा देवि दत्त्वा कृपाब्धे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् मातस्वत्पादपद्मं न विविधकुसुमैः पूजितं जातु भक्त्या गातुं नैवाहमीशे जडमधिरलसस्त्वद्गुणान् दिव्यपद्यैः मूके सेवाविहीनेऽप्यनुपमकुसुमाम् अर्भकेऽम्बेव कृत्वा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् शान्त्याद्याः सम्पदो मे वितर शुभकरीर्नित्यतद्भिन्नबोधं वैराग्यं मोक्षवाञ्छा अपि लघुकलय श्रीशिवा सेव्यमाने विद्यातीर्थादियोगि प्रवरकर सरोजातसम्पूजिताङ्घ्रे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् सच्चिद्रूपात्मनो मे श्रुतिमनननिदिध्यासनान्याशु मातः सम्पाद्य स्वान्तमेतद्रुचियुतमनिशं निर्विकल्पे समाधौ तुङ्गातीराकराजद्वरगृहविलसच्चक्रराजासनस्थे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम् इदानीं सङ्घछात्रैः गीतामहिमा संस्कृतसम्भाषणद्वारा प्रसूयते। मोहमुद्गरमिति तस्य श्लोकस्य नाम एतत्। प्रथमं श्लोकं वदतम्। भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति डुक्कृङ्करणे। एतत् अहमपि जानामि। अस्य श्लोकस्य नाम भज गोविन्दम् इति। न साधारणजनाः लोके एतस्य नाम भज गोविन्दम् इति वदन्ति। परम् अस्य श्लोकस्य कर्तारः
नाशयन्ति च अत एव मोहमुद्गरं नाम एव उचितम्। भवतु एकम् उत्तमं श्लोकं मोहमुद्गरात् वदतं शृण्मः। भवतु किं वदावः? आम् ज्ञातम्। भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि येन मुरारिसमर्च क्रियते तस्य यमेन न चर्चा। आहा कियन्मधुरं गायथः। मधुरः श्लोकः मधुरतरं गानम्। मधुरतमः तु तस्यार्थः। आम् आम् मधुरतमः एव सदा भगवद्गीता पठितव्या इति जनाः वदन्ति। तस्य पठनेन कः लाभः? किं भवति? यदि युवां जानतः कृपया वदतम्। सम्यक् पृष्टं त्वया। क्व वा गीता माता क्व वा अल्पबुद्धिः अहं। परं तां मातरं नत्वा तस्याः महिमानं वक्तुं प्रयत्नं करोमि। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी। भवतु हे सखी त्वम् एकं गीताश्लोकं जानासि किम्? एकमेव जानामि। सदा मम पिता तं वदति। तर्हि तं श्लोकं वद। वयमपि शृण्मः। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। तस्य श्लोकस्य अर्थं जानासि वा? न जानामि। आवामपि न जानावः। युवामेव वदतम्। आम् आम् यः मनुष्यः श्रद्धावान् भवति सः एव ज्ञानं प्राप्नोति। ज्ञानयुतः नरः शोकरहितः भवति। ज्ञानं नाम किम्? ज्ञानं नाम अहम् इति यत् जानामि सः न देहः। देहः तु नश्वरः। देहे आत्मा प्रकाशते। आत्मा तु अनश्वरः इति बोधः एव ज्ञानम्। ज्ञानेन किं प्रयोजनम्? ज्ञानयुतः नरः शोकरहितः भवति। यदि पिता वा पुत्रः वा मरणं प्राप्नोति तदा न रोदिति। यदि धनलाभः भवति तदा न गर्वितः भवति। सुखं वा दुःखं वा समं भावयति। मानापमानयोः मित्रारिपक्षयोः तुल्यः भवति। तत् कथं शक्यम्? त्वमेव पश्य। एकः दरिद्रः पर्णकुटीरे वसति। साधारणम् अन्नं खादति। तृप्तः भवति। एकः धनिकः उन्नते प्रासादे वसति। उत्तमानि फलानि खाद्यानि खादति। सः अपि तृप्तः भवति। तत्र दरिद्रतृप्तिः धनिकतृप्तिः इति व्यत्यासः भवति किम्? नैव नैव। तृप्तिस्तु तृप्तिरेव। अपि च एकः नरः स्वधनं याचकेभ्यः दीनेभ्यः च वितरति। साधारणवस्त्रैः स्वदेहम् अलङ्करोति। अन्यः उत्तमैः वस्त्रैः आभरणैः स्वदेहम् अलङ्करोति। उभयोः विषये मनस्सन्तोषः एक एव खलु? आम् वस्तुतः दरिद्रनरस्य तृप्तिः एव भयरहिता। यतः धनिकैः आभरणानि रक्षितव्यानि वस्त्राणि पालयितव्यानि इति भयं दरिद्रनरस्य हृदये नैव सम्भवति। सः तु सुखी विचरति। आम् आम् सुष्ठुक्तम्। एतदेव ज्ञानम्। गीतापठनात् मनुष्यस्य मनः शान्तः भवति। सः आशारहितः भवति। आशा दुःखस्य कारणं खलु? आम् आशाविरहितः
वर्तते न बहिः। अत एव गीताचार्यः वदति उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः इति। यः मनुष्यः आशादिदोषान् जयति सः तस्य बन्धुः, यः मनुष्यः न जयति सः तस्य रिपुः। कः दोषान् दूरीकरोति? अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी। यस्य मनसि द्वेषः नास्ति, कारुण्यम् अस्ति, ममकारः नास्ति, अहङ्कारः नास्ति, क्षमा अस्ति, सः दोषान् दूरीकरोति। कामक्रोधादिरहितः अविद्यादिरहितः दोषान् दूरीकरोति। अवश्यं भगवान् अस्मान् रक्षति वा? मास्तु संशयः तत्र, संशयात्मा विनश्यति खलु। लोके वस्तुक्रयणसमये ग्यारण्टी कार्ड् इति एकं पत्रं यच्छति विक्रेता, तत् स्वीकृत्य गच्छामः खलु। परं भगवान् पार्थसारथिः अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् इति। आजीवनपर्यन्तं रक्षामि, योगक्षेमं वहामि इति ग्यारण्टी कार्ड् दत्तवान् खलु। कुतः तत्र संशयः? सः अवश्यं रक्षति, रक्षिष्यति च। आहा, इदानीम् अस्माभिः गीतामहिमा ज्ञाताः। इतः परं वयमपि युवाभ्यां सह संस्कृतकक्ष्यां प्रति आगमिष्यामः, गीतां पठिष्यामः, ज्ञानिनः भूत्वा परोपकारं करिष्यामः, आत्मबन्धवः भविष्यामः। आगच्छन्तु सर्वे, मिलित्वा गीतां गायामः। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सर्वधर्मान् परित्यज्य मामेकं
Bye.
ಶಾರದಾ ದೇವಿ ಕಿ ಜಯ.
ಹರ ಹರ ನಮಃ ಪಾರ್ವತಿ ಪತಯೇ ರಾಧಾ ಮನಮೋಹನ ಮೇಘಶ್ಯಾಮ ಮಂಗಳಧಾಮ ರಾಧಾ ಮನಮೋಹನ ಮೇಘಶ್ಯಾಮ ಗೋಪಿಕಾ ಜೀವನ ಸ್ಮರಣಂ ಗರುಡಗಮನ ತವ ಚರಣ ಕಮಲ ಮನಸಿಲ ಗರುಡಗಮನ ತವ ಚರಣ ಕಮಲ ಮನಸಿಲ ಶರಣ
Thank you.
Krishna
इति अनुजा ज्ञान राम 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 कृतज्ञज्ञाय देवाय ज्योतिषां पतये नमः इति रामायणे महर्षिः अगस्त्यः वदति। इह सभायाम् उपस्थितेभ्यः सर्वेभ्यः भक्तवर्येभ्यः नमस्कारपूर्वकं धन्यवादं निवेदयामः। सर्वेभ्यः धन्यवादाः। राम राम राम।